गति षड्विंश द्वाविंश वा अर्थधात्वर्थाः सन्ति। अव इति धातोः भविजे प्रपञ्चसारतन्त्रस्य खड्त्रिंशत् चतुश्चत्वारिंशत्तमः श्लोकः पठ्यते। तेजस्यनन्यगे चिति निरतन्दे निष्कले सदानन्दे सूक्ष्मे च सर्वतो सुहृत्पदर्वयतादे अलक्ष्ये इति आर्या। ओम ध्वनि सर्वेभ्यः सम्यक् श्रूयते। एवम् इति चित्रमपि अवलोक्यते। जी सम्यक् याति आचार्य। एवम्। इतर तेजसो वैलक्षण्यम् इतर तेजः किं? वह्नितेजम्। वह्नितेजस तेजसः सूर्य तेजसः चंद्र तेजसः तारक तेजसम् अपेक्ष्य तारक तेजसम् अपेक्ष्य अस्य तेजसः वैलक्षण्यम् अनन्यगत्वे हेतुः चिति इति। अनन्यगः भवति तत्र अन्योन्यस्मिन् एतेषां संक्रमः भवति तेजसाम्। एकः न्यासविद्या वर्तते तस्मिन् वर्तते स्वामिन् स्वस्मिन् स्वदत्तं स्वदीयम्। अस्य पूर्वं वर्तते अग्नेः द्युम्नोदातमसि ब्रह्मन् तमसि विश्वसृक् अग्नेर् तेजोदा तमसि द्युम्नोदा सूर्यस्य ओजोदा तमसि चन्द्रमस उपयाम गृहीतोऽसि इन्द्रस्य त्वा ब्रह्मण महसे ब्रह्मणे त्वा नम इति इत्यात्मानं युञ्जीत। विभूरसि वसुरणवो विभूरसि वसुरण्यो विभूरसि ब्रह्मणः त्वा वसुरणवो विभूरसि। तत् एतेषां तेजानाम् अन्योन्यत्र अन्यगतिः भवति। सूर्य चन्द्रमसः तेज सहस्रारे सौरतेजः चन्द्रमसि चन्द्रमसः तेजः अग्नौ अग्नितेजः तारके एवं गतिर्भवति। एतेषाम् अन्योन्यस्मिन् गतिर्भवति। किन्तु चितिः चिन्मात्रतया अवस्थितिः यदानीं भवति तेजसा स्वप्रकाशात्मनः येषु अन्यत्र गतिः न भवति। अतएव प्रोक्तम् अनन्यगः। तेजसि अनन्यगे चिति निरद्वन्द्वे निष्कले सदानन्दे। द्वन्द्वः सद्वितीयत्वा भावात्। यद्वा द्वन्द्वः अशना पिपाशा जरा मृत्यु और ये द्वन्द्वानां शीतोष्ण सुख दुःख अशना पिपासा इत्यादि द्वन्द्वेभ्यः विनिर्मुक्तः चिति निरद्वन्द्वे निष्कले कल अवयवे कलः तत्र कला नाम अवयवत्वं। यद्वा कल शब्दसंज्ञानयोः कलनं निरवयवत्वात् निष्कला सदानन्दे आनन्दे किंचित्कत्व कादाचित्कत्व संकोच सातिशयत्वादि सातिशयत्वादीन् व्यावृत्य सदातनत्वम् आनन्दे सिद्ध्यते। तो एवं अनन्यगे चिति निर्द्वन्द्वे निष्कले सदानन्दे सूक्ष्मे च तत्र सूक्ष्मे च सर्वतो मुखकरपादनयनादिलक्षणे अलक्ष्ये। सूक्ष्मे तत्र सूक्ष्मत्वे सति अपि सर्वत्र तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वारचिर्विश्वतो मुखः सोग्रभुग्विभजन् तिष्ठन् आहारमजरः कविः। तस्मिन् तस्याः शिखायाः मध्ये परमात्मा व्यवस्थितः। सूक्ष्मत्वे सति अपि तस्मिन् सम्पूर्णं सन्निविष्टं तस्मिन् सर्वं प्रतिष्ठितं। सूक्ष्मे च सर्वतो मुखकरपदनयनादिलक्षणे अलक्ष्ये। सर्वतः इत्यस्य मुख कर पद नयन इत्यादिभ्यः
अन्वयः भविष्यति। सर्वतः पाणिपादो यत् सर्वतोक्षिशिरो मुखः सर्वतः श्रुतिमान् लोके सर्वमावृत्य तिष्ठति। सर्वतः एवं नयनाक्षणे अलक्ष्ये स्वेन स्वप्रकाशात्मना स्वसंविदाकारतया तत्र अलक्ष्ये अर्थात इदङ्कारास्पदत्वा अनुपपत्तेः अलक्ष्यम्। एवं स्वामिनि संहृत्य एवं कर्णेन्द्रिय वर्ग निर्गमापीतः विलीन पुण्य पापो निःश्वसन् ब्रह्मभूत एव स्यात्। स्वामिनि संहृत्य एवं कर्णेन्द्रिय वर्ग निर्गमापीतः, तो कर्णेन्द्रिय वर्गाणां क्वचित् सुषुप्त्यादौ ते बीजरूपेण अवस्थितिर्भवति, पुनः ततः व्युत्थानम् अन्तःकरण बहिष्करणादीनां स्वस्वविषयेषु एतेषां प्रवृत्तिर्भवति। किन्तु एवं यदि अनन्यगे निर्द्वन्द्वे निष्कले सदानन्दे संग चेतः संह्रियते तो तदानीं निर्गमापेतः पुनः एतेषां निर्गमः न भवति, पुण्यपापयोः च लयः भवति। पुण्यानामपि लयः भवति, पाप्मनामपि लयः भवति। ब्रह्मविद्या पातकानि पुण्यानि च विनाशयति। प्रायशः सर्वो जन एवमेव भावयति यत् ब्रह्मविद्यया महत् पातकं महत् पुण्यं भवति और पुण्यस्य तत्र पातकम् अपि ब्रह्मविद्या नष्टं भवति और पुण्यम् अपि भवति। अपुण्य पुण्यो परमे यम पुनरभव निर्भरा शान्ताः सन्न्यासिनो यान्ति तस्मै मोक्षात्मने नमः। तो यति यतयः प्रायशः प्रणवः यतिभ्यः एव उपास्यते, अत एव प्रणवोपासकानां यतीनां पाप्मना पुण्यानामपि विलयः जायते। निरुच्छ्वसन् ब्रह्मभूत निरुच्छ्वासः अत्र आयत्त प्राणः इत्येवस्य अर्थः स्यात्। साधारणतया उच्छ्वासः उच्छ्वासः भवति विक्षेपसः भुवः। इदानीं विक्षिप्तानां श्वासप्रश्वासयोः किं भवति, श्वासप्रश्वासयोः वैषम्यं भवति। येषां श्वासप्रश्वासयोर्यथोक्तं श्वासप्रश्वासयोः सञ्चारः न भवति, किन्तु अत्र उत् इति प्रत्ययपूर्वकम् उच्छ्वसन् इत्यनेन आयत्त प्राणः इत्येव अर्थः अत्र सुसङ्गतं क्लिष्टतरः प्रतिभाति। ब्रह्मभूत एव स्यात्, तत्र ब्रह्मसि ब्रह्म व्यतिरिक्ते यदि क्वापि तस्य अवस्थानं न भवति, क्वापि न निरुध्यते, ब्रह्म भूत एव स्यात् इति अत्र हेतुगर्भा उक्तिः वर्तते। ब्रह्म सन् ब्रह्माप्येते। ब्रह्मभूत एव स्यात् तत्र एवकारेण ब्रह्म व्यतिरिक्तानां व्यावर्तनम् अपि भवति सावधारणम्, और ब्रह्मभूत एव स्यात् इत्यनेन ब्रह्म एव सन् ब्रह्मभूतः भवति, ब्रह्मीभूतः सन् ब्रह्म एव भवति। तत्र ब्रह्मणः उक्तं ब्रह्मणः किं भवति, ब्रह्मणः भूतो एव ब्रह्म, पुरुष व्यापार तंत्राभावात्, तो ब्रह्मभूत एव ब्रह्म सन् एव ब्रह्म। अथवा एतावता ये सद्यः मुक्ति इति विवेक्षया प्रणवोपासकस्य उत्तमाधिकारिणां कृते ब्रह्मप्राप्तिः प्रोक्तं 45 श्लोकपर्यन्तम्। अथवा वैकल्पिकेन योगोपेता पंचावस्थाक्रमेण विज्ञाय ताभिर्युञ्जीत यदा योगी सत्यप्रसिद्धये मुक्ते। तो एकाक्षर प्रणवः, ये पुरा प्रोक्तं ह्रस्वं दहति पापानि। ह्रस्व अर्थात त्रैश्वर्य उदात्त एक स्वरीय उदात्त एकाक्षरः अथर्वण प्रवणः प्रणवः यदि जप्यते तेन पाप्मा नश्यन्ति। सर्वेषाम् अपि पापानां संघाते समुपस्थिते सहस्रं 12 प्रणवस्य जपेद्यते। यदि सर्वेषामेव पापानां युगपद्देव उपस्थितिर्भवति तर्हि तत् प्रशमनार्थं 12 प्रणवस्य जपं कुर्यात्, तेन यतयः यथावत् ब्रह्म सन् ब्रह्मैव भवति। अथवा उत्तमपक्षे तु अन्वयव्यतिरेकेण अवस्थात्रितयानां चतुर्थस्य 3 अवस्थासु अन्वयः
त्रिस्रीणाम् अवस्थानां त्रिद्वयाणां चतुर्तुर्येण व्यतिरेकः अनया रीत्या प्रणवस्य कला प्रणवानां मात्राणां प्रणवस्य मात्राणां विवेके कृते सति यदानीं स्वमहिम्नि अवस्थीयते तद्भवति उत्तमपक्षः। अत्र भवति कृतोपास्ति अर्थात उपास्य ब्रह्मणा शब्दब्रह्मणि निष्णातः परब्रह्मादिगच्छति। शब्दब्रह्म नाम प्रणव एव। प्रणवस्य उपासनया यथा ब्रह्मतत्त्वस्य स्वात्माभेदेन अभ्युपगमः भवति तद्भवति विलीनपुण्यपापो निरुच्छ्वसन् ब्रह्मभूतये एव स्यात्। ततोपि किञ्चित् येषां कषायादिपरिपाकः एतावता न सञ्जातः तेभ्यः अथवा योगो वेदाः पञ्चावस्था क्रमेण विज्ञाय ताभिर्युञ्जीत सदा योगी सत्यप्रसिद्धये मुक्तये। सत्यः इहापि सद्योमुक्तिरेव भवति, किन्तु पञ्चावस्था अत्र पञ्च अवयवप्रणवसन्दर्भः अत्र वर्तते। अकारेण जागृत उकारेण स्वप्न मकारेण सुषुप्ति अर्धमात्रया तुरीय नादेन तुरीयातीत अवस्था। तो पंचसु अवस्थासु क्रमेण अर्थात एकैकं कृत्वा व्युत्क्रमेण अपि स्यात्। तत्र क्रमात् क्रमः तत् केवलं तस्य आग्रहः अत्र नास्ति। यदि त्रिसृषु तद् किं प्रोक्तं श्रीमद्भागवतस्य 12मे अध्याये स्मृत्यन्वयात् त्रिगुणवृत्तिदृगिन्द्रियेषः स्मृत्यन्वयात् योऽहं जगार यः येन मया स्वप्नः सोऽहम् इदानीं स्वपिमि सुखमम स्वाप्सम् अस्य स्मृतेरन्वयः अहम् इति स्मृतेरन्वयः भवति तुरीया। तस्य तुरीयस्य त्रिसृषु अन्वयात् स्मृत्यन्वयात् त्रिगुणवृत्तिः दृक् त्रिगुणानां तमसा भवति स्वापः रजसा स्वप्नमादिशेत् और सत्वेन जागृत अवस्था। तो जागृतादि गुणत्रयाणां वृत्तीनां या साक्षी त्रिगुणवृत्ति दृग् इंद्रिये स भवति इंद्रियाणाम् ईश्वरः अर्थात ऋषिकेशः। ऋषिकाणि इंद्रियाणि येषाम् ईश्वरः ऋषिकेशः। विलीन पुण्यपापो निःश्वसन् ब्रह्म अथवा क्रमेण विज्ञाय ताभिर्युञ्जीत योगी। अत्र यद्यपि यत्र जागृताति तत्र अन्वयव्यतिरेकः अत्र न भवति। आगमिकानां मते त्रिसृषु चतुर्थः तैलवदासीच्यः चतुर्थः तुरीयः जागृत स्वप्नावस्थायामपि भवति सुषुप्त्यवस्थायामपि भवति सुषुप्त्यवस्थायां भवति स्वप्नावस्थायां भवति जागृतावस्थायामपि भवति। एवं तत्र व्यतिरेकः न कस्यापि। गौड़पादाचार्य भगवतः रीत्या तु एतेषां तत्र क्रमेण विहाय ताभिर्युञ्जीत अर्थात तत्र भवति अन्यथा गृह्णतः स्वप्नः निद्रा तत्त्वमजानतः विपर्यासे तयोक्षिणे तुरीयं पदमश्नुते। स्वप्नावस्थायाम् अन्यथा ग्रहणं भवति, जागृतावस्थायां स्वप्नावस्थायां जागृतावस्थायामपि अन्यथा ग्रहणं भवति, स्वप्नावस्थायामपि अन्यथा ग्रहणं भवति। निद्रा तत्त्वमजानतः यदि तत्त्वं न ज्ञायते तत्त्वज्ञानात् यः स्वात्माभेदेन यस्य विभुगमः न अनाभूत अवस्थात्रये साक्षिणः आत्मनः तस्य स्वप्ना सुषुप्ति अवस्थायां तस्य पुनः जागृतादि अवस्थासु व्युत्थानं भवति विपर्यासे तयोः क्षीणे। गोविंद भगवद्गुरुपादाचार्याणां मते सुषुप्त्यवस्थापि विपर्यासः जागृतावस्था विपर्यासः स्वप्नावस्था विपर्यासः। यदानीं तुरीये चित्तसमाधानेन तुरीयस्य अभ्युपगमेन यदानीं विपर्यासः नश्यति तुरीयं पदमश्नुते तदानीं तुरीयपदम् अश्नुते। तो ताभिर्युञ्जीत योगी सद्यः प्रसिद्धये मुक्तये अर्थात अत्र आगमिकं मतम् अवलम्ब्य जागृतादीनाम् अत्र बाधः न भवति। मातृकाचक्रविवेके अस्माभिः अधीतं तत्र तुरीयातीत अवस्था भवति। तुरीयातीत अवस्थायाः चतुर्षु अवस्थासु अनुगतिः न स्पर्श एव नास्ति। तो तत्र तुरीया अवस्था भवति नेमि सदृशं
यस्य परितः जागृत स्वप्न सुषुप्ति इत्यादि जागृत स्वप्न सुषुप्ति वासकतया शक्तिश्चया दीप्यते। ये जागृत स्वप्न सुषुप्ति अवस्थायां दक्षिणामूर्ति स्तोत्रे वर्तते। तत् माया परिभ्रामितः, मायया पुरुषः जागृतादि अवस्थासु भ्रमति एव। तस्य भ्रमणं भवति। कदा जागृतावस्थातः वित्तता स्वप्ना, स्वप्नावस्थातः जागृतावस्था, तुरीय अवस्था तत्र भवति नेमि सदृशं। रथचक्रं यथा नेमि इत्यस्य परितः भ्रमति, एवं जागृतादीनाम् अवस्थानाम् अनुवर्तनं भवति। किन्तु तुरीय अवस्थायाः तत्र तुरीयातीत अवस्थायाः एभ्यः परामर्शः न भवति, स्पर्शः न भवति, लेपश्च न भवति। तो ताभिर्युञ्जीत सदा योगी सत्यः प्रसिद्धये मुक्तये तत्कथं करणीयम्। इदानीम् एकैकावस्था परिभाष्यते और ताभिः योगी सदा सद्यः युञ्जीत। जागृत स्वप्न सुषुप्ति तुरीय तदधीतके च तास्तास्तु। अत्र आगमिकत्वात् प्रसंगस्य तदतीते तुरीयातीत अवस्था के कैषाचित् मते यदि तुरीयः भवति तुरीयातीतः भवति तस्य तुरीयातीतस्य अपरः कश्चित् तुरीयातीतः स्यात्, ततोपि तुरीयातीत एवं अनवस्था दोषः स्यात्। अत एव तद्व्यावर्तनाय जागृतादि अवस्था चतुष्टय एव स्वीक्रियते। तासु स्वैः इन्द्रियैर्यदात्मा भुङ्क्ते भोगान् स जागरो भवति। जागृत स्वप्न सुषुप्तौ तुरीय तदतीतके च तास्तु जागृत अवस्था किम एतासु अवस्थासु जागृत अवस्था भवति इन्द्रियैर्यदा आत्मा भोगान् भुङ्क्ते। अर्थात ज्ञानं जागृत विषयेन्द्रिय सन्निकर्षजन्य प्रतीतिः यस्मिन् अवस्थायां भवति सा अवस्था भवति जागृत। संज्ञारहितैरपि तैः अस्यानुभवो यदानीं विषयेन्द्रिय विषयेषु असत्सु इंद्रियाणां तेभ्यः सन्निकर्षे अपि असति मनसा एव यदानीं विषयाणाम् अनुभवः भवति तदानीं भवति स्वप्नः। तो अत्र आगमिकत्वात् प्रकरणस्य जागृतादि अवस्थानाम् आगमिकी परिभाषा अत्र दीयते और वेदोक्त अथर्वणश्रुति यद्वा मुण्डकोपनिषत् इत्या माण्डुक्य इत्यादि कारिकासु यत् प्रोक्तं तदत्र न प्रोक्तं। यतो हि आगमिकस्य किञ्चित् मन्दमध्याधिकारवताम् एव आगमे अधिकारः भवति। अत एव तेषाम् अधिकार वैराग्य इत्यादि अभ्यास वैराग्य परिपाकस्य अनुरूप एव उपायः एभ्यः दीयते। तो तत्र पञ्चावस्थां परिकल्प्य त्रिभिः चतुर्णां व्यावर्तनं कृते सति केषाञ्चित् मातृकाचक्र विवेके तो शिव जागृत शिव सुषुप्ति शिव स्वप्न शिव तुरीय एवं भवति। अणोरपि जागृत स्वप्न सुषुप्ति तुरीय भवति। शिवस्य जागृत अवस्थायां सर्वेषाम् अणूनां जागृत स्वप्न सुषुप्ति इत्यादि अवस्थानाम् आवर्तनं भवति। कथं तर्हि अस्तित्व सिद्धिः इति अच्छा ये जातौ। तो आत्मसंज्ञारहिते ही पुनः स्वप्नः यदि येषाम् अनुभवः यदानीम् अनुभवः अपि न भवति आत्मनि रुद्धयुक्त्या नैराकुल्यं तदानीं सुषुप्तिः। तो एवं इतरतेजसो वैलक्षण तत्र हेतुः निष्कल इति ततः सदानन्दत्वम् अस्ति चेत् एवं विधमानन्दं कुतो नोपलभ्यते सर्वैः तत्राह सूक्ष्मैः। कथं तर्हि अस्तित्वम् सिद्धिरिति तत्राह सर्वथा इति। एवं अप्यविषयत्वम् आह अलक्ष्य इति करणेन्द्रियवर्गी यस्माद् बोधाद् निर्गच्छति उत्पद्यते स अपेतः अपगतो यस्य सततोक्तः। अत एव विलीनपुण्यपापादित्वम् अपि सम्भवति। नो चेत् इदानीं करणेन्द्रियवर्गाणां यत्र विलयः न भवति करणेन्द्रियविलय वर्गाणां यदबोधाद् विनिर्गमः न भवति और तस्य बोधे सति तत्र पापपुण्ययोः तत्र नाशः न सिद्ध्यति। यावद् भोगः अवशिष्यते
तावत् जागृतावस्थायां व्युत्थानं भवति। यावत् किञ्चित् भोगः अवशिष्टः तदानीं स्वप्नावस्थायां व्युत्थानं भवति। किमपि भोगः इदानीं न अवशिष्टः जडावस्था उत्पन्नाः तदानीं सुषुप्त्यवस्थायां स्थितिर्भवति। त्रितेभ्यः अतीतः यदानीं भवति तदानीं भवति पुण्यपापयोः नाशः। तदधिगमे अश्लेषविनाशो पौर्वापरयोर अघयोः। तत्र यद्यपि सूत्रकारेण अघयोरेव लिखितं तत्र अघः इति उक्ते सति यत्किमपि देहादि तादात्म्यहेतु तत् अघ एव, पुण्यं वा स्यात् पाप्मा वा स्यात्। सर्वव्यवहारेष्वपि कर्तुं कर्त्रीं बीजबिन्दुना इति कांतात्मक प्रणव साधनम उच्चारणादिरहितम स्वाभाविकम योगमाह अथवा योगीति। तो अथवा इति वैकल्पितेन यत् प्रोक्तं तत्र अस्मिन् प्रसंगे पंच अवयव प्रणवस्य तत्र विनियोगः भवति। पंच अवयव प्रणवस्य अनुसंधानेन पंचावस्थानां जागृतादि जागृत स्वप्न सुषुप्ति तुरीय तुरीय तुरीयातीत इत्यादि पंचानाम अवस्थानां विवेकः भवति। अत्र विवेक इति स्थाने उक्तं ताभिर्युञ्जीत सदा योगी। अब अत्र अन्वय व्यतिरेकः नास्ति। यदि उपास्य ब्रह्मणः प्रसंगः स्यात् चेत् तत्र अन्वय व्यतिरेकः नास्ति। तत्र योगी त्रिभिरुञ्जीत युञ्जीत। तो जागृतादि अवस्थासु अपि यत् स्थूलं तर्पयते विष्णुं सूक्ष्मं प्रविविक्तं तु तैजसं प्रविविक्तभुक् तैजसम् आनन्दभुक् तथा प्राज्ञं त्रिधा भोगं निबोधता स भुञ्जानो न लिप्यते। तो एवं भवति तत्र त्रिभिरेव युञ्जीत। तत्र आगमिकाः वेदान्तिमते तु त्रिसृणां जागृतादीनां न्यक्कारः भवति। अर्थात् व्यतिरेकैव भाव्यते। अन्वयाय तत्र अन्वयः तर्हि एव भवति यदि जागृतादीनां कश्चित् पृथक् सत्ता स्यात्। एवं वेदान्ति मते अकार उकारे उकार मकारे मकार ओंकार मकार ओंकारे ओंकारो अहमेवात्मा चिदात्मकः। एवं रीत्या आत्मचिन्तनं क्रियते वैदिक पक्षे। आगमिका अन्येषां पक्षे अकार ब्रह्म उकारे तत्र स्वच्छन्दतः तत्र आगम एव वर्तते। किन्तु अकार ब्रह्म विष्णु रुद्र इत्यादि अकार ब्रह्म उकार विष्णु मकार रुद्रः एवं पौराणिकानां भवति प्रणवो। तत्रापि स्कन्दादौ प्रणवकल्पादौ प्रणवस्य महद्व्याख्या वर्तते। बहुप्रकारं तस्य उपरि विदुषां यतीनां टीका टिप्पण्यादयः अपि बहूनि प्राप्यन्ते। तो तत्र विस्तारः अत्र नास्ति। अत्र केवलं प्रपञ्चसारस्य आगमिकत्वात् पंचावयव प्रणवः तत्र अकारादिषु इतो अकारादिषु व्यतिरेकः न भवति। जागृत सुषुप्त्यवस्थायां स्वप्न जागरयोः व्यतिरेकः भवति। जागृतावस्थायां स्वप्न सुषुप्त्योर्व्यतिरेकः भवति। सुषुप्त्य स्वप्नावस्थायां स्वप्न और जागृत अवस्था द्वयोः व्यतिरेकः भवति। तद्वदत्र विचारः न क्रियते। पश्यति परं यदात्मानिस्तमसा चेतसा तुरीयं तत् आत्मपरमात्मपदयोरभेदतो व्याप्नुयात् यथा योगी तच्च तुरीयातीतं तस्यापि भवेत् न दूरतो मुक्तिः। तस्यापि अपि इत्यनेन पुरा यत् सद्यो मुक्ति प्रसंगः सद्यो मुक्ति प्रकरणं प्रोक्तं तस्य वैकल्पिकेन अत्र तृतीयः उपायः अत्र उपन्यस्यते। पश्यति परं यदात्मा निस्तमसा यदानीं चेतसा तुरीयम् आत्मा निस्तमसा तम इत्यादीनां केषाञ्चित् मते जागृत स्वप्नेति उभयोः एव हेतुः। तत्र जागृतादीनां भवति माया और स्वप्नादीनां भवति अविद्या और माया इति अविद्या इत्यादि उभयोः मूला विद्या तूला विद्या इति रीत्या उभयोरपि तमसा अज्ञानेनैव उभयोः संभवः भवति। तो यदानीं निस्तमसः तमसा जागृत स्वप्न सुषुप्ति इति एभ्यः विनिर्मुक्तः चेतसा तुरीयं पदं यदानीं पश्यति आत्मा परमात्मपदयोरभेदतः पश्यति यदानीं व्याप्नुयात् तदानीं यदानीं तस्य व्याप्तिर्भवति
तस्य अवस्थायाः तुरीयातीत इति संज्ञा भवति तस्यापि भवेत् न दूरतो मुक्तिः अनया रीत्या अपि आगमकरीत्या अपि यः अभेदज्ञानम् अनुसन्दधति अर्थात् विमर्शम् आत्मनः अभेद विमर्शं करोति अर्थात् अद्वैतम् आत्मानं विमर्शति तुरीयातीत अवस्थायां स्थितस्य तस्यापि भवेत् न दूरतो मुक्तिः स च सद्यः मुक्तिः अर्थात् तस्यापि मुक्तिः आसन्ना एव तर्हि एव अत्र प्रोक्तम् उपेयत्वात् तत्र उपेयः भवति प्रत्यगात्मा उपायः भवति प्रणवोच्चारणं प्रणवस्य ध्यानं प्रणवस्य मात्राणां विवेकः तो एवं तत् नित्यमुक्तः नित्यमुक्तिप्रसन्ने नित्यमुक्तिप्रसंगे जिज्ञास्य ब्रह्मणः यदि उपास्य ब्रह्मणः यदि जिज्ञास्य ब्रह्मणि पर्यवसानं भवति तो तदानीं तो नित्य विमुक्तस्य विमुच्यते इति उपनिषद्वचनात् तस्य मुक्तिः दूरतः नास्ति अर्थात् विमुक्तस्य मुच्यते मुक्तः सन् ब्रह्माप्येति चतुर्थः पंचमः पर्याय अत्र भवन्ति मंदाः मंदतराः ये विवेकादौ येषां भवति विवेकचूडामण्यां भगवता भाष्यकारेण प्रोक्तं मेधावी पुरुषो विद्वान् ऊहापोह विचक्षणः मेधावी अतीव श्रुतम् अधिगच्छति यत् श्रुतम् अधिगतं तत् दीर्घं यावत् धर्तुं यस्य सामर्थ्यं स भवति मेधावी पुरुषः अत्र पुरुषः नाम किमपि पुरुषेण तादात्म्यपन्नः इति वा अर्थः स्यात् योषिदादीनामपि पुरा स्वीकारः नैव आसीत् इदानीं भवति तत्र येषामपि ये केचन अधिकृताः योषिदादय अपि इति भगवता भाष्यकारेण एकस्मिंश्चित् कारिकायाम् एवं प्रोक्तं योषिदादय अपि इति लिखितम् प्रणवे नित्यमुक्तस्य न भयं विद्यते क्वचित् प्रणव चापर स्मृत अपरे य एवं विजानाति स मुनिर्नेतरो जनः अस्य कारिकायाः व्याख्यानावसरे भाष्यावसरे भगवता भाष्यकारेण प्रोक्तं यत् ये केचन इति योषिदादय अपि अर्थात् योषिदादीनामपि अस्त्येव अधिकारः तत्र आत्मनः साक्षात्कारे सर्वेषाम् अधिकारः भवत्येव अर्थित्वे सति अथवा चतुर्थे पंचमे पर्याये वैकल्येन अथवा सूक्ष्माख्यायां पश्यन्त्यां मध्यमाख्यवैखर्याः वैखर्योः सषुम्णा अग्रगयोऽपि सुषुम्णाग्रगयोऽपि युञ्जात् जागृतादिभिः पवनं बीजोच्चारो जागृतबिन्दु स्वप्न सुषुप्तिरभिनादः शक्त्यात्मकं तुरीयं शान्ते लय आत्मनस्तुरीयान्तम् ये एकान्ततः आगमिकाः सन्ति स्वच्छन्दतन्त्र यत्वा प्रत्यभिज्ञा हृदय इत्यादीनां परिशीलयितारः तेषां मते केवलं सुषुम्ना नाड़ी और तेषु संचरतः संचरन् पवनस्य पश्यन्त्यादीनां समन्वयेन किं भवति आत्मनः आत्मनि अवस्थानं भवति सुषुम्नाग्रगयोः युञ्जात् जागृतादिभिः पवनं तत्र जागृत अवस्था भवति जागृत अवस्था पिंगलायां यदानीं प्राणः पिंगलायां संचरति सुषुप्त्य न स्वप्नावस्था पिंगलायां सुषुप्त्यवस्था भवति इडायां और सुषुम्नायां भवति तुरीयावस्था तो जागृत स्वप्न सुषुप्ति इति तो जागृत स्वप्न जागृत अवस्था तुरीय सदृशी भवति अतएव पृथक् तत्र जागृत अवस्था एव तुरीय अवस्था प्रबुद्धानां कृते तुरीय अवस्था जागृत अवस्था सदृशी भवति अतएव अस्य उल्लेखः तत्र न कृतं पश्यन्त्यां मध्यमाख्यवैखर्यां वैखरी जागृत अवस्था भवति पश्यन्ति वैखरी विश्वविग्रह मध्यमा बुद्धि संस्थिता और पश्यन्ति भवति ईश्वरस्थानीय ब्रह्मस्थानीय परा मध्यमा ईश्वरस्थानीय मध्यमा पश्यन्ति और व्यष्टि जीवस्थानीयाः भवति मध्यमा और वैखरी विश्वविग्रह स्थूलतमा वैखरी
सुषुम्ना ग्रगयोरपि युञ्ज्यात् जागृतादिभिः पवनो। ये संचरन् सुषुम्ना नाड्यां संचरन् जागृतादिभिः पवनं संचरति। तत्र जागृतादीनाम् अत्र किं नाम ईश्वरप्रतिविज्ञायाम् आगमसङ्ग्रहाधिकारे न कस्मिंश्चित् अधिकारे तत्र प्राणः भवति जागृतावस्था, अपानः भवति सुषुप्त्यवस्था, उदानः भवति स्वप्नावस्था, उदानः अ, उदानं उदानं शुद्धः पाठः उदानः वा उदानं वा उदानः आचार्य। उदानः भवति सुषुप्ति तुरीयावस्था, व्यानः भवति तुरीयातीत अवस्था। तत्र आगमिकानां मते तत् सकलाः भवन्ति प्रलय विज्ञानकला प्रलयकला मंत्र मंत्रमहेश्वर पंचानाम अवस्थी प्राण अपान उदान अत्र विक्रमः वर्तते। शुक्लयजुर्वेदीयानाम् आचमनादौ भोजनेपि विक्रमः वर्तते, तद्वदिहापि वर्तते। प्राणः जागृत, अपानः स्वप्नः और सुषुप्ति उदानः, तुरीयः भवति व्यानः, तुरीयातीतः भवति उदानः। प्राण अपान व्यान तुरीयः भवति उदानः, तुरीयातीतः व्यानः। एवं पंचसु अवस्थासु एतेषां बीजोच्चारो जागृतबिन्दुः स्वप्नः सुषुप्तिरपि नादः। तत्र बीजोच्चारः इत्यनेन अकार उकार मकार एतेषाम् एव बीजरूपेण प्रायशः उल्लेखः भवति। अकारः जागृत, उकारः स्वप्नः, मकारः सुषुप्तिः, अर्धेन्दुः व्यान उदानस्थानीयः, अर्धेन्दुः तुरीयः और नादः तुरीयातीतः। शक्त्यात्मकं तुरीयं शान्ते लय आत्मानस्तुरीयान्तम् अंगुष्ठगुल्फजानुद्वितयञ्च गुदञ्च सीविनी मेडरं नाभिर्हृदयङ्ग्रीवा सलम्बिकाग्रं तथैव नासा च भ्रूमध्यललाटाग्रं सुषुम्नाग्रं द्वादशान्तमित्येव। उत्तमाधिकारिणः मध्यमाधिकारिणः मन्दाधिकारिणः युक्ताः युयुक्षवः युञ्जानाः युयुक्षवः तत्र अधिकारतारतम्येन उपायान्तराणि दीयन्ते। यतोहि सर्वो जनाः ये तस्य प्रक्रिया अजातवादप्रक्रिया अतीव निर्विण्णानां कृते त्रिसृषु अवस्थासु जागदादिषु अवस्थासु कस्येषां मिथ्यात्वनिश्चयदार्ढ्यं यनमानं सुदृढं भवति यतेभ्यः स्वप्नेऽपि अपि ये येषां किं भवति ये प्रत्याक्षेप्तारः तेषु अपि येषां सत्यत्वबुद्धिर्न भवति। सर्वत्र सत्यत्वबुद्धिं निदधानाः प्रतिपक्षिणः न तैर्विपदामः इति तत्र भवति। तेषां मिथ्यात्वनिश्चयदार्ढ्यम् अत्र सर्वाधिकं भवति। अत्युत्तमापक यत्र किमपि वैकल्यं स्यात् या श्रीचन्द्रमनिदादिषु आसक्तिः स्यात् केनचित् प्रतिबन्धेन तत्र वेदोक्तस्य प्रणवस्य अनुसन्धाने सामर्थ्यं न भवति। तेषां कृते मन्दतर इत्यादि तारतम्येन सर्वान्ते आगमिकानां मतम् अत्र उपस्थितं। तदागमे मूलकन्दनाभि हृतकण्ठतालु भ्रूमध्य ललाट ब्रह्मरन्ध्र द्वादशान्तिति पर्यन्तं नादोच्चारणेन भवति आत्मनः समाधानम्। उन्मन्यां भवति आत्मनः तत्र समाधानम् और समन्यां भवति तत्र स्वात्माराम पंजर विलीन तेजसे इति यथा गुरुपादुकायां प्रोक्तं तत्र स्वात्माराम पंजरे प्रविलीयते। उत्क्रांतो परकाय प्रवेशने चागतौ च पुनः स्वतनौ स्थानानि धारणाया प्रोक्तानि मरुप्रयोग विधि निपुणैः। उत्क्रांतौ उत्क्रामन्तं स्थितं वापि यदानीं प्राणानाम् उत्क्रमणसमये तत्र भ्रूमध्ये प्राणान् निवेश्य भ्रूमध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति विद्वान् इत्यादि रीत्या उत्क्रमण विधानं यत् तत्र प्रोक्तं
तत्र उत्क्रमे उत्क्रान्तिः भवति यत्र उत्क्रम्य अंशम् आदाय विचारः क्रियते। तत्र आसीत् ब्रह्मसूत्रे सन्ति आश्मरथ्यः आश्मरथिः अन्यः कः इति आश्मरत् काशकृत्स्नः औडुलोमी एतेषाम् आचार्याणां मते उत्क्रमणं भवति पुर्यष्टकस्य सूक्ष्मशरीरस्य। तो यदानीं सूक्ष्मशरीरस्य उत्क्रमणं भवति तदानीं तस्मिन् समये और यस्मिन् परकायप्रवेशः अपि तत्र सिद्ध्या तत्र दीक्षादिसमये गुरुणा परकायप्रवेशः शिष्यशरीरे प्रविश्यते। द्वितीयः केषाञ्चित् मते योगिभ्यः व्यसोः अर्थात् निष्प्राणस्य कोणपि अपि प्रविश्य स पूर्वं यथावत् जीवति। यथा आद्यशङ्कराचार्यवर्याः सुधन्वनः राज्ञः शरीरे प्रविष्टः। परकायप्रवेशने च आगतौ च पुनः स्वतनौ ततः उत्क्रान्तेरनन्तरं परकायप्रवेशानन्तरं यदानीं स्वशरीरे पुनः प्रविश्यति स्थानानि धारणायाः प्रोक्तानि मरुत्प्रयोगविधिने ये प्राणशक्तेः प्रयोगनैपुण्यं येषां भवति, ये प्राणशक्तेः विनियोगे अतीव निपुणाः प्रयोगे तेभ्यः अंगुष्ठगुल्फान्ते यद्वा गुल्फे जानोः द्वये गुदे सीवनी मेढ्रे नाभि हृदये सालम्बिके सलम्बिका लम्बिका इति भवति। लम्बिका भवति एष स्तन इवावलम्बते सैषा इन्द्रयोनिः इति तैत्तिरीयाणां पाठे वर्तते। आलुमूले एक इन्द्रयोनिः सदृशः लम्बायमानः तस्यापि केषाञ्चित् सर्वे प्रायशः अस्माकं मते तस्यैव लम्बिका इति भवति। मतान्तरे जिह्वाग्रम् एव लम्बिकाग्रम् इति केषाञ्चित् मते मन्यते। तथैव नासा च भ्रूमध्यललाटाग्रं सुषुम्नाग्रं तथैव नासा च सुषुम्नाग्रं द्वादशान्तमित्येव द्वादशान्तपर्यन्तं मरुत्प्रयोगविधिनैपुण्ये कस्मिन् स्थाने कस्य धारणा क्रियते कस्य वायोः धारणा क्रियते एवं ये विधिपूर्वकं गुरुक्रमात् ये जानन्ति तेषां तेभ्यः उत्क्रमणसमये परकायप्रवेशसमये और स्वशरीरं परित्यज्य यदि क्वचित् अन्यत्र व्यवह्रियते पुनः स्वशरीरप्रवेशसमये एवं विधा धारणा करणीयम् इति अत्र प्रतिपादितं। स्थानेषु येषु आत्मनः संयोगसमीकरणकर्मणोऽभ्यासात् अचिरेण उत्क्रान्त्याद्या भवन्ति संसिद्धयः प्रसिद्धतराः। येषु स्थानेषु अर्थात् अंगुष्ठ गुल्फजानुद्वय गुदा सीवनी मेढ्र इत्यादि स्थानेषु मनः संयोगं कृत्वा तत्र धारणां कृत्वा यद्वा मनसः संयोगं कृत्वा समीकरणकर्मणोऽभ्यासात् संयोग समीकरणं नाम क्रिया भवति तस्य अभ्यासेन अचिरेण उत्क्रान्त्याद्या भवन्ति संसिद्धयः। अचिरेण अत्र यदि उपायान्तरम् अवलम्बते प्रार्थनादि उपायान्तरं ये किम् एकः किं भवति एकः श्रुतीनां मूर्धानं ययो लाक्षारश्मि हरि अस्य सौन्दर्यलहर्या कस्यचित् मन्दिरस्य यन्त्रं निर्माय सहस्रारे संस्थाप्य तस्य षष्ट्यधिक-30 दिनपर्यन्तम् अनुष्ठानेन ये उत्क्रान्तिसिद्धिः जायते। स योगी अर्थात् उपासकः सत्येन उपासनाबलेन शरीरान् प्रवेष्टुं समर्थः भवति। किन्तु तत्र एकवर्षपरिमितं लगति। ममाप्येदौ मातः शिरसि दयाधेहि चरणौ ययो लाक्षारश्मि ययो पाद्यं पाथः पशुपतिजटाजूटतटिनि। अस्य सौन्दर्यलहर्या एकवर्षपर्यन्तम् अस्य
अभ्यासेन शरीरात् उत्क्रम्य स यत्र क्वापि योगी सुखं विहर्तुं शक्नोति, अन्य शरीरम् अपि प्रवेष्टुं शक्नोति। किन्तु यदि अनेन मरुत्प्रयोगविधिनिपुणैः वायोः प्राणपानव्यानुदानसमाननाकुर्म कृकर्ण देवदत्त धनञ्जय एतेषां प्रयोगे ये निपुणाः सन्ति दशवायुना तेषाम् अचिरेण उत्क्रान्तात्याः संसिद्धयः भवन्ति। तत्क्षणात् एव ते शरीरं त्यक्त्वा अन्यशरीरं प्रवेष्टुं ततः पुनः आगत्य पुनः स्वतनुं स्वशरीरं प्रवेष्टुं समर्थाः भवन्ति, संसिद्धयः प्रसिद्धतराः। कंठे भ्रूमध्ये हृदिनाभौ सर्वांगके स्मरेत् क्रमशः लवरस लवरसमीरः वर्णैः अनिलसमा कालवञ्जनेयं स्यात्। इदानीं कालवञ्जनप्रयोगः योगिनः एक तस्मिन् स्वच्छन्दतन्त्रे हठयोगप्रदीपिकायाम् अपि आगच्छति। योगिनां यदि गोरखवाणी इत्यस्मिन्नपि वर्तते, उन्मुनि नाद में बैठे योगी ऐसे ही काल ठगाई। कालवञ्चनं योगिनः कालं वञ्चयन्ति। यदानीम् आसन्न मृत्युः तदानीं ते वृत्तिम् उन्मनि अवस्थायां वृत्तिं प्राप्नुवन्ति और तत्र कालस्य गतिः नास्ति। कालस्य समनी अवस्थायां समनी अवस्थायां कालः भवति एकमात्रा। उन्मनी अवस्थायाम् अस्मात् कालस्य एकमात्रायाः 532 वा तमः भागः भवति। ततः अस्मात् सूक्ष्मतरं कालं नास्तीव रघुध्वा इति हारितेन मुनिना भगवान् परशुरामः उपदिष्टः। तत्र कालस्य गतिरेव नास्ति। यद्वा माण्डूक्यरीत्या भवति, माण्डूक्यरीत्या भूतं भविष्यति सर्वम् ओङ्कारमेव यच्चान्यत्रिकालातीतं तदप्योङ्कारः। समन्यवस्थायां कालस्य भूत भविष्यत् वर्तमान इति त्रिगुणात्मकः कालस्य त्रयो अवस्थात्रयात्मकः कालः भवति और यच्चान्यत्रिकालातीतं तदप्योङ्कारमेव, अर्थात भूत भविष्यत् वर्तमानेभ्यः अतीतः यद्वा भूतात् पूर्वम् और भविष्यत् इत्यस्मात् अग्रे यदवशिष्यते तच्च प्रणव एवं भावयन् कालवञ्चना भवति। तो ये सर्वेषां वशे नास्ति एवं चिन्तनम्। अतएव कंठे भ्रूमध्ये हृदये नाभौ सर्वांगे एकैकं कृत्वा स्मरणं कृत्वा लवारस लका दम पम रम और हम समीर नाम यम, आकाश नाम हम, तो लम बम रम यम हम इति स्थानेषु अत्र यतो हि व्युत्क्रमेण पाठः भवति तो एवं करणीयं। कंठे भ्रूमध्ये हृदि नाभौ लम, हृदये वम, भ्रूमध्ये रम, कंठे हम और सर्वांगे हम। एवं पंचमहाभूतानां पंच बीजाक्षराणि यत् स्मर्यते तदनन्तरं कालवञ्चना भवति। एभ्यः अतीतः उन्मन्यवस्थायाः समन्यवस्थायाः अतीतः उन्मन्यां यदान्यवस्थितिः भवति तदानीं योगी कालं वञ्चयति, अर्थात् कालस्य तत्र गतिः नास्ति। अवनिजनानलमारुतविहाय शक्तिभिश्च तद्बीजैः सारूप्यमात्मनश्च प्रतिनीत्वा तत्तदाशु चेति सुखी। येषां बीजमन्त्रेण अवनिः लं जलं वं अनलः रं मारुतः यं विहाय सः हं येषां शक्तिभिश्च तद्बीजैः सारूप्यमात्मनश्च प्रतिनीत्वा। आत्मनः सारूप्यं तत्ते शरीराकारभूतानां भूतानां यद्विशोधनं, यथा शरीरं भवति पार्थिवं शरीरं तो तब भवति लं, तद्वद् अम्मयं शरीरं भवति, तद्वद् तैजसं शरीरं भवति, यथा स्थूलशरीरं तद्वदेव अपरम् अपि शरीरं भवति। एवं वायव्यशरीरम् आकाशशरीरं सारूप्यं भावयन् प्रतिनीत्वा तत्तद आशुजेति सुखी। अस्य नाम भूतजयः। भूतजयेन
एवं प्रोक्तैर्योगैर आयोजयतो अनुभवं तथात्मानम् अचिरेण भवति सिद्धिः समस्त संसार मोचिनी नित्याः। तो केवलं पंचमहाभूतानां तत्तद्बीजाक्षराणां बीजाक्षरोपेता वेदानां यदानीं योगी स्वात्मा भेदेन अतः स्वात्मा भेदेन शरीराभेदेन चिन्तनं करोति तस्य अनुभवम् एवं कुर्वतः योगिनः आत्मनः आत्मसिद्धिर्भवति स आत्मानं प्रत्यभिजानाति समस्तसंसारमोचिनी नित्या। ईदृशी सिद्धिः संसारमोचिनी। संसारस्य संसरणं तेन संसरणात् प्रमुच्यते और नित्या सिद्धिर्भवति। नित्या सिद्धि या अणिमा लघुमा महिमा इत्यादीनां तु प्रत्युत समादौ व्युत्थाने उपसर्गाः एव योगिनः प्रतिपादयन्ति। नित्या सिद्धिः एवं विधा भवति इति योगमार्गभेदै प्रतिदिनमारूढयोगयुक्तधिया सिद्धय उपलभ्यन्ते मुक्तिपुरी संवेशनद्वारा। प्रणवोपासकस्य सर्वादो विवेकपूर्वकम् आत्मानात्म विवेचनं ये उत्तमाधिकारिणः विवेकवैराग्यसम्पन्नाः षट् सम्पत्ति वन्तः षट्सम्पन्नाः साधनचतुष्टयसम्पन्नाः मुमुक्षवः एकान्ततः मुमुक्षवः तेषां कृते माण्डुक्य एव अलम्। एक बार उपनिषद वर्तते मुक्तिकोपनिषद। तत्र भगवान् श्रीरामः हनुमते उपदिशति। उपनिषदानां तत्र शताधिकोपनिषदानाम् उल्लेखं विधाय तदनन्तरं ये एकान्ततः मोक्षैकशरणाः मोक्षवाः सन्ति तेषां कृते केवलं किं माण्डुक्योपनिषद् एव पर्याप्तं। माण्डुक्योपनिषत् उक्तरीत्या अवस्थात्रयस्य विवेके कृते सति स तु मुक्तः भवति। किन्तु प्रतिबद्धानां तत्तत्प्रतिबद्धानुरूपी यक्षानुरूपावली दीयते। तत्तत्प्रतिबन्धपुरस्सरं योगमार्गभेदेन प्रणवस्य उपासनायाः बहुविधाः प्रकाराः सन्ति। तान् प्रतिपाद्य प्रतिदिनम् आरूढयोगयुक्तधिया। आरूढयोगः अर्थात् योगारूढः। योगारूढस्य तस्यैव शमः कारणमुच्यते। यावत् योगारूढ तर्हि एव योगारूढस्य योगिनः युयुक्षोः योगिनः उभयोः व्यापारयोः बहुभेदः। आरुक्षोर्मुनिर्योगः योगं कर्म कारणमुच्यते। तो निष्काम कर्मानुष्ठानेन ईश्वराराधनेन उपासनया चित्तैकाग्रतां सम्पाद्य कर्मानुष्ठानेन कर्तव्याशयस्य विशुद्धिं सम्पाद्य स योगी भवति मोक्षे अधिकारी। योगारूढ़ भवति। योगारूढ़स्य तस्यैव योगी यद् कश्चित् युयुक्षु स्यात् एकः कर्म कुर्वाणः अपरः तस्य योगारूढ़ः जायते तन्न यः योगी योगम् आरुरुक्षोः तस्यैव यदानीं कर्मणा तस्य कार्यसिद्धिः अर्थात् कर्तव्याशय विशुद्धिः चित्तैकाग्रता इत्यादीनां सम्पादनं अभूत् सैव योगी योगारूढ़ः भवति। प्रतिदिनम् आरूढयोगयुक्तधिया। तो प्रायशः प्रणवस्य उपदेशः योगारूढ़ योगपट्टाभिषेकानन्तरं क्रियते। तो तथापि श्रवणार्थी सहस्रं तु योगाभ्यासी शतं जपित। 100 प्रणवे योगाभ्यासिनः अधिकारः वर्तते। अब योगाभ्यासः नाम विक्षिप्तचित्तः। विक्षिप्तचित्तस्य योगाभ्यासे अधिकारः भवति। मूढ़स्य और ये केवलं बुद्धितत्त्वैकनिविष्टाः तेषां सांख्ययोग वैशेषिकादौ अधिकारः भवति। तत्र अर्थित्वाधिकार इत्यादि तारतम्येन प्रतिदिनम् आरूढयोगयुक्तधिया सिद्धयः योगमार्गभेदैः उपर्युक्तयोगमार्गभेदैः सिद्धय उपलभ्यन्ते। तो ता सिद्धिः इतरसिद्धिवत् मोक्षस्य प्रतीपाः न भवन्ति। तथाप्येते नीता दशशतमखाद्यादिविशदा तवद्वारोपान्ता सिद्धिविरणिमात्या विरवरा। अस्य केनचित् महात्मना एवं अर्थः कृतम् कि पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानामसुलभा। तथाप्येते नीता दशशतमखाद्यादिविशद। यद्वा शतमखमुखाद्या शतमखा इन्द्रः प्रमुखः येषां ते 10
दिक्पालाः दशशतमखाद्यादिविशद शतमखमुखाद्यादिविशद तवद्वारोपान्तः श्रीचक्रस्य द्वारोपान्तः प्रथमरेखायाम् एति स्थानं प्राप्नोत्। अब अत्र देवता तु नैव सन्ति, अत्र सिद्धा एव सन्ति, योगिन्यः वा सन्ति, सिद्धाः गुरवः सन्ति, अन्ये पुं देवतानाम् अत्र कश्चित् क्वापि प्रवेशः न भवति इति कृत्वा सिता ये ते स्थितिविरनिमात्य अभिरमर। येषां स्थितिः कथं स्यात्? अणिमादिसिद्धिरूपेण इन्द्रादीनां तत्र स्थितिरभवत्। ये अयम् अर्थः कर्णपरम्पराया प्राप्यते, पुस्तकेन क्वापि लिखितम्, किन्तु मे अतीव रोचते। तत्रैक सकल तत्र ते समाधौ व्युत्थाने उपसर्गाः सिद्धयः, ते समाधौ उपसर्गाः व्युत्थाने सिद्धयः इति अणिमादिसिद्धानां यद्वा ऐश्वर्याणां मतप्रसङ्गः अस्ति। मुक्तिपुरी संवेशन द्वाराः सिद्धयः। मुक्तिपुरी एव श्रीचक्र साम्राज्यं, तस्य प्रवेशन द्वाराः दशद्वाराः सन्ति। येषां प्रवेशन द्वारा सिद्धयः उपलभ्यते। अपरः भवति मोक्षस्य शमो विचारः सन्तोषः चतुर्थः साधुसङ्गमः। मोक्षस्य द्वारपालाः सन्ति। तो मुक्तिपुरी संवेशन द्वाराणां चतुर्णां द्वारपालानां प्रसादन रूपा सिद्धयः अनेन योग मार्गेण प्राप्यन्ते। शमः प्राप्यते, विचारः भवति, सूक्ष्म किं भवति, विचारः भवति, किं सुविचारणा सिद्धिः जायते, और शमः विचारः संतोषः भवति। नित्यानित्य अनित्ये यदा अनात्मनि कृतके नश्वरे संसारे कागरिष्ठावत् तच्चबुद्धिः उत्पद्यते। नित्ये शुद्धबुद्धमुक्त स्वात्मस्वरूपे भवति निष्ठा, तत्र सन्तुष्टः समोविचारश्चतुर्थः साधुसङ्गः। मूढा ज्योति सिद्धदर्शनम्। सहस्रारचक्रे द्वादशान्ते वा ये ज्योतिस्वरूपं ध्यायन्ति ते यी सिद्धानां दर्शनं भवति। लैसिका अलौकिका सर्वविधानां सिद्धानां दर्शनं भवति, गुरोश्च प्राप्तिर्भवति। तो एवं मुक्तिपुरी संप्रवेशन द्वाराः सिद्धयः उपलभ्यन्ते। तस्य सिद्धावस्थायाः प्रसूचिकाः अवस्था का कंपः, शरीरे कंपः भवति, पुलकः, रोमाञ्चः, आनन्दस्य संप्लवः भवति, वैमल्यं शरीरे अतीव मलराहित्यम् अतीव स्वात्मानम् अतीव पवित्रं भावयति। स्थैर्यं नाम दीर्घं यावत् सुखम् एकस्मिन् आसने स्थातुं तस्य योग्यता भवति। लाघवान् शरीरे लघुता इत्यादिभ्यः सकल प्रकाशवित्ते, सकल प्रकाशे संपूर्ण अवस्था तत्र चित्तवृत्तीनां यद्वा स्वप्रकाशात्मनः तत्र स्वप्रकाशात्मनः अवस्थिति स्वप्रकाशचित्ते इति अष्टावस्था प्रसूचिका सिद्धे। यदि आदौ कंपः भवति, तदनन्तरं पुलकः, तदनन्तरम् आनन्दी भवति, तदनन्तरं वैमल्यम् आणवो माय्य कार्मल इत्यादीनां अपाकरणं भवति। तेन स्थावरं स्थैर्यं प्राप्यते, शरीरे चित्ते वा लघुता भाव्यते। तेन सकल प्रकाशरूपिणी स्वप्रत्यगात्मनि अवस्थानं भवति। एता इति अवस्था प्रसूचिका सिद्धेः। कस्य? येन प्रणव उपासनायाः भेदानां प्रणवोपासनानाम् भेदानां भेदाः येन समाश्रिताः, तस्य एवं विधा अष्टप्रकाराः सिद्धिसूचकानि लक्षणानि उत्पद्यन्ते। त्रिकालज्ञानं त्रैकालिकज्ञानं भूतभविष्यद्वर्तमान इति तेन करतलगत आमलकवत् सर्वं ज्ञायते। ऊह तर्हि ऊह मनोज्ञता अर्थात मन अतीव रुचिता,
छंदतो मरुदरोधः मनोज्ञता छंदतो मरुदरोधः नाड़ी संक्रमण विधिर वाक्सिद्धिर्देहतश्च देहाप्तिः देहतश्च देहाप्तिः ज्योति प्रकाशनम चेति अष्टौ स्युः प्रत्ययायुजस्सिद्धि आदौ सिद्धि सूचकानि लक्षणानि तदनन्तरं सिद्धि प्रत्ययाः तदनन्तरम् अणिमा महिमा तथा गरिमा लगिमेशिता वशित्वञ्च प्राप्तिः प्राकाम्यश्चेति अष्टैश्वर्याणि योगयुक्तस्य अष्टैश्वर्यसमेतो जीवनमुक्तः प्रवक्ष्यते योगी योगानुभावानंद महाअमृतरसपानानंद निर्भरः सततम् इत्येवं प्रणवविधिः समीरितोऽयं भक्त्यातं प्रभजति यो जपाति भेदैः स प्राप्नोति प्राप्नोति अनुतति नित्यशुद्ध बुद्धं तद्विष्णोः परमतरं पदं नराग्र्य एवं प्रपञ्चसारस्य मूलस्य पाठः जातः अस्य वृत्तिः प्रपञ्चसारविवरणं श्वः करिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्मा परमार्थावभास नारायण आचार्य चरण कमलेभ्यो नमो नमः। Dipangirya, Namo Narayan. Nam Mente Sami Kitna. Om Namo Narayan, sir, beta. नारायण नारायण